अथैकादशः सर्गः। तम् मन्मथशरैर्विद्धम् कामवेगवशानुगम् उवाच पृथिवीपालम् कैकेयी दारुणम् वचः। नास्मि विप्रकृता देवकेन चिन्नावमानिता। अभिप्रायस्तु मे कश्चित्तमिच्छामि त्वया कृतम्। प्रतिज्ञाम् प्रतिजानीष्व यदि त्वम् कर्तुमिच्छसि। अथ ते व्याहरिष्यामि यथाभिप्रार्थितम् मया। तामुवाच महाराजः कैकेयीमीषदुत्स्मयः। कामी हस्तेन सङ्गृह्य मूर्धजेषु भुवि स्थिताम्। अवलिप्तेन जानासि त्वत्तः प्रियतरो मम। मनुजो मनुजव्याघ्राद्रामादन्यो न विद्यते। तेनाजय्येन मुख्येन राघवेण महात्मना। शपेते जीवनार्हेण ब्रूहि यन्मनसेप्सितम्। यम् मुहूर्तमपश्यंस्तु न जीवेतमहम् ध्रुवम्। तेन रामेण कैकेयी शपेते वचनक्रियाम्। आत्मना चात्मजैश्चान्यैर्वृणेयम् मनुजर्षभम्। तेन रामेण कैकेयी शपेते वचनक्रियाम्। भद्रे हृदयमप्येतदनुमृष्योद्धरस्व मे। एतत्समीक्ष्य कैकेयी ब्रूहि यत्साधु मन्यसे। बलमात्मनि पश्यन्ती न विशङ्कितुमर्हसि। करिष्यामि तव प्रीतिम् सुकृतेनापि ते शपे। सा तदर्थमना देवी तमभिप्रायमागतम्। निर्माध्यस्थ्याच्च हर्षाच्च बभाषे दुर्वचम् वचः। तेन वाक्येन सम्भृष्टा तमभिप्रायमात्मनः। व्याजहारमहाघोरमभ्यागतमिवान्तकम्। यथाक्रमेण शपसे वरम् मम ददासि च। तच्छृण्वन्तु त्रयस्त्रिंशद्देवाः सेन्द्रपुरोगमाः। चन्द्रादित्यौ नभश्चैव ग्रहा रात्र्यहनीदिशः। जगच्च पृथिवी चेयम् स गन्धर्वाः स राक्षसाः। निशाचराणि भूतानि गृहेषु गृहदेवताः। यानि चान्यानि भूतानि जानीयुर्भाषितम् तव। सत्यसन्धो महातेजा धर्मज्ञः सत्यवाक्शुचिः। वरम् मम ददात्येष सर्वे शृण्वन्तु दैवताः। इति देवी महेश्वासम् परिगृह्याभिशस्य च। ततः परमुवाचेदम् वरदम् काममोहितम्। स्मर राजन् पुरावृत्तम् तस्मिन् देवासुरे रणे। तत्र त्वाम् च्यावयच्छत्रुस्तव जीवितमन्तरा। तत्र चापि मया देव यत्त्वम् समभिरक्षितः। जाग्रत्यायतमानायास्ततो मे प्रददौ वरौ। तौ दत्तौ च वरौ देव निक्षेपौ मृगयाम्यहम्। तवैव पृथिवीपाल सकाशे रघुनन्दन। तत्प्रतिश्रुत्य धर्मेण न चेद्दास्यसि मे वरम्। अद्यैव हि प्रहास्यामि जीवितम् त्वद्विमानिता। वाङ्मात्रेण तदा राजा कैकेय्या स्ववशे कृतः। प्रचस्कन्दविनाशाय पाशम् मृग इवात्मनः। ततः परमुवाचेदम् वरदम् काममोहितम्। वरौ देयौ त्वया देव तदा दत्तौ महीपते। तौ तावदहमद्यैव वक्ष्यामि शृणु मे वचः। अभिषेकसमारम्भो राघवस्योपकल्पितः। अनेनैवाभिषेकेण भरतो मेऽभिषिच्यताम्। यो द्वितीयो वरो देव दत्तः प्रीतेन मे त्वया। तदा देवासुरे युद्धे तस्य कालोऽयमागतः। 95 च वर्षाणि दण्डकारण्यमाश्रितः। चीराजिनधरो धीरो रामो भवतु तापसः। भरतो भजतामद्य यौवराज्यमकण्टकम्। एष मे परमः कामो दत्तमेव वरम् वृणे। अद्य चैव हि पश्येयम् प्रयान्तम् राघवम् वने। स राजराजो भव सत्यसङ्गरः कुलम् च शीलम् च हि जन्म रक्ष च। परत्रवासे हि वदन्त्यनुत्तमम् तपोधनाः सत्यवचो हितम् नृणाम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 11 सर्गः।